सरस्वती स्तोत्रम्। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिधुतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोपितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थितिभीतपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं। परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगं परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगं सुरमौलिमणिधुतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोपितचन्द्रशिवं तव नौमि सरस्वती पादयुगं गुणनैककुलं स्थितिभीतपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिधुतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोपितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थितिभीतपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्ध्यसुधाहिमधामयुतं शरदम्बबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिधुतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोपितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थितिभीतपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्ध्यसुधाहिमधामयुतं शरदम्बबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं। सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगं। सुरमौलिमणिधुतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोपितचन्द्रशिवं तव नौमि सरस्वती पादयुगं। गुणनैककुलं स्थितिभीतपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगं। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगं। शशिशुद्धसुधाहिमधामयुतं शरदम्बबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगं। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगं। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगं। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगं। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगं। सुरमौलिमणिधुतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोपितचन्द्रशिवं तव नौमि सरस्वती पादयुगं। गुणनैककुलं स्थितिभीतपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगं। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगं। शशिशुद्धसुधाहिमधामयुतं शरदम्बबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगं। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिधुतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोपितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थितिभीतपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिधुतिशुभ्रकरं विषयादिमहाभयवर्णहरं। निजकान्तिविलोपितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थितिभीतपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिधुतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोपितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थितिभीतपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिधुतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोपितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थितिभीतपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधाहिमधामयुतं शरदम्बबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्जविभूषितभूतिभवं भवभावविभाषितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपादमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। परिपूर्णमनोरथधामनिधिं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादतलं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिधुतिशुभ्रकरं विषयादिमहाभयवर्णहरं निजकान्तिविलोपितचन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलं स्थितिभीतपदं गुणगौरवगर्वितसत्यपदं। कमलोदरकोमलपादतलम्। तव नौमि सरस्वती पादयुगम्।